प्रदाय नमो अन्ध्रे जहनीयसे नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्ताराय नमः शम्भवे जमयो भवे नमः शङ्कराय जमयस्कराय नमः शिवाय शिवतराय नमस्तीर्थ्याय गूर्याय नमः भार्याय भार्याय नमः प्रतरणाय दोत्तरणाय नमः आधार्याय लाज्याय नमः शिष्याय भेन्याय नमः शिगत्याय प्रवाह्याय च नमयिरण्याय च प्रबध्याय नमः क्रिगंशिलाय क्षयणाय नमः कवर्धिने च पुलस्तये नमो गोष्ठ्याय गुह्याय नमः स्वल्प्याय गेह्याय नमः काट्याय जगस्वरेष्ठाय नमो आतलय्याय निवेश्याय नमः पागुंधव्याय जलजस्याय नमः शुष्क्याय हरित्याय नमो लोप्याय जोलभ्याय नमः ऊर्व्याय शून्याय नमः पन्याय वन्नसज्जाय नमो प्रमाणाय नाभिघ्नते नमः आक्षितते च प्रक्षितते नमो वह्विरेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवर्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माहेर्मा रोमो येषाम् किञ्चनाममद याते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृजीवसे इमागुम् रुद्राय तमसेकभद्दिने क्षयधीराय प्रभामहे मदम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणाना रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायजेऽभिना तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकम् मानमुक्षन्तमुदमानमुक्षितम् मानोधीः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानसोकेतनये मान आयुषिमानो गोषुमानो अस्वेषुरीरिषः वीरान्मानो रुद्रभाविनोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रमस्मेते अस्तु रक्षा जनाधिजदेव प्रोह्यथा जनः शर्मयच्छद्विवरः स्तुहि श्रुतङ्गर्तसदम् युवानम् मृगन्न भीममुपहत्वमग्रम् मुरुडाजहृत्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामघवध्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचरपिनाकम् बिभ्रतागैः विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषाकम् सहस्रयो जने मधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाचलाः नीलग्रीवास्य दिगण्ठादिवगम् रुद्रावुपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कभर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्पधिरक्षय ऐलभृतायव्युधः ये तीर्थानि प्रचरन्ति शुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयो जने वधन्वानि तन्मसि
नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषभस्केभ्यो 10 प्राचेर्दश दक्षिणा 10 प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयम् ददेयम् विश्वायश्च नोक्वेष्टितम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतम् पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः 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 ॐ अग्ना विष्णो सजाशसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तम् च आधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनोश्च मे जन्म च मे वन्म च मेऽङ्गानि च मे स्थानि च मे पुरोगंश च मे शरीराणि च मे ज्येष्ठम् च आधिपत्यम् च मे मन्युश्च मे भावश्च मे मश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भर्ष्मा च मे द्राघ्या च मे वृद्धम् च मे वृद्धिश्च मे भक्तिम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे तुषश्च मे क्रीडा च मे बोधश्च मे जातम् च मे जनिष्ठम्